अथ द्वितीयाष्टके पञ्चमः प्रश्नः प्रारम्भः। राणारक्षति विश्वमेजत हिर्यो भूत्वा बहुधा बहूनि सैत्सर्वं यानसे यो देवो देवेषु विभोरन्तः आवृतोदाक्षेत्रियद्भगदृशाः तमित्प्राणम् मनसोपशिक्षत अग्रम् देवानामिदमुत्तनो हविः मनसश्चित्तेदम् भूतम् भव्यम् च गुप्यते तद्धि देवेष्वग्रियम् आनयेतु पुरस्थिरम् सह देवैरमहवम् मनःश्रेयश्रेयसि कर्मणयज्ञपदम् दधत् ऋषताहमेवागिदगो हविः विराट् देवी पुरोहिता हव्यवाणवायिनी यया रूपाणि बहुधा वदन्ति एषा कुंसि देवाः परमे चरित्रे सा नो विराडनपस्फुरन्ति वाग्देवी जुषदा विदगम् हविः चक्षुर्देवानाम् ज्योतिरमृतेऽन्यक्तम् तस्य विज्ञानाय बहुधा विधीयते तस्य सुम्नमशीमहि आनोहासीद्विलक्षणम् आयुर्न्नप्रदीहीजिताम् आनन्दाश्चक्षुषा वयम् जीवाज्योतिरशीमहि सुभज्योतिरुतामुदम् श्रोत्रेण भद्रमुदशृण्वन्ति सत्यम् श्रोत्रेण वाचम् बहुधोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वादिश आशृणोमि येन प्राच्या उत दक्षिणा शृण्वन्त्युत्तरात् तदिच्छ्रोत्रम् बहुधोद्यमानम् हरान्ननेभिः परिसर्वम् बभूव देहि वाजन्यो अस्य स्वन्दः राष्ट्रमाविशसोऽनृतावत् यो रोहितो विश्वमिदम् जान स नो राष्ट्रेषु सुधिताम् ददातु प्रजाभिर्वृद्धम् जनुषा मुपस्थम् ताभिः समोरथाभिदक्षर्वीः यातुम् प्रवश्यन्निह राष्ट्रमाः आहार्षेत् राष्ट्रमिह रोहितः पृथव्यास्थदभिन्नास्तु तस्मभ्यम् जावा पृथिवी शक्परेभिः राष्ट्रम् दुहाथामिह रेवदेभिः भीमवृषरोहितो विश्वरूपः समाचक्राणप्ररुहोरुहश्च दिवम् गत्वाय महतामहिम्ना हिनो राष्ट्रमनुत्तमै सहस्वेन यास्ते विशस्तमसा सम्बभूः गायत्रम् वत्समनुतास्त आगुः तास्ताविशन्तुमहसास्वेन सम्मादा पुत्राख्ये द्रोहितः भूयमुक्रामृतः पृष्णिमादरः इन्द्रेण शैजा प्रमृणैधिशत्रोन् आभोरोहितोऽशुनादभित्यः सप्तासोऽमृतस्वादसंमुखः रोहितोऽद्या वा पृथिवीतिजान तस्मिक्वस्तन्तुम् परमेष्ठीतदान तस्मिन् शिष्ये अजेकवाद अदृगुहद्या वा पृथिवीबलेन रोहितोऽद्या वा पृथिवी अदृगुहद तेन स्वस्थभिदम् तेन नाकः स्वान्तरिक्षेरजसोऽभिमानः तेन देवाः सुवरन्दविन्दन् सुषेवन्त्वा भानवो दीदिवागुंसम् समग्रासो जुह्वो जातवेदः उक्षन्दित्वा वायुमाकृतेन सगुंसमग्नेयुग से भोजनानि अग्ने शर्धमहते सौभगाय तवद्युम्नान्युत्तमानि सन्तु सञ्जास्पत्यगुंसुयमाकृणश्व शत्रो यतामभितिष्ठामहागुंसि पुनर्न इन्द्रो मघवा ददातु धनाशक्रोधन्यस्वराधाः अनुवाचीनम् कृणतान्याचितोमनः सृष्टीनास्य हविषोदुषाणः यानि नो जिनन्धनानि यहर्थशोरमन्युनाः इन्द्रानुविन्दनस्तानि अनेन हविषामनः इन्द्र आशाभ्यः परि सर्वाभ्योभयङ्करदुर्षिणिः आगोत्येत्वा कामायित्वा समृते त्वा प्रोदधे अमृतत्वाय जीवसे आगोदिनस्यावसे काममस्य समृद्धि इन्द्रस्य इञ्जते धियः आगोदिम् देवीम् मनसः प्रोदधे यज्ञस्य माता सुहवा मे अस्तु यदिच्छामि मनसा सकामः विधेयमेन हृदये निविष्टम् सेदग्निरत्नेकमृत्येन तत्र वाजीतमयो वीडुपाणिः सहस्रपाथाक्षरा समेति आशानान्ताशापालेभ्यः तिरुभ्यो अमृतेभ्यः इदम् भूतस्याध्यक्षेभ्यः विधेमहविषावयम् विश्वा आशामधुना सकंसृजामि हनमीवा आवोषधयो भवन्तु अयम् यजमानो मृधोऽभ्यस्यताम् गृहीरा पशवः सन्तु सर्वे अग्निः सोमो वरुणो मित्र इन्द्रः बृहस्पतिः सविताय सहस्री पूषाणो गोभिरवसा सरस्वती अष्टारूपाणि समनक्तु यज्ञैः अष्टारूपाणि दधति सरस्वती पूषा भगवं सविता नो ददातु बृहस्पतिर्दतदिन्द्रसहस्रम् मित्रो दाता वरुणः सोमो अग्निः आनोभरभगमिन्द्रद्युमन्दम् विदे देष्णस्य धीमहि प्रदेके पूर्व इव पप्रथे कामो अस्मे समापृणावसुपदेवसूनाम्
इमम् कामम् मन्दयागोभिरश्वैः चन्द्रवत आराधसा पप्रथश्च स्वर्यवो मतिभिस्तुभ्यम् विप्राः इन्द्राविवाहकुशिकासो अक्रन् इन्द्रस्य न वीर्याणि प्रवोचम् तानि चकारप्रथमानि वज्री अहन्न हिमन्वपस्तदत्त प्रवक्षणाभिनत्पर्वतानाम् अहन्न हिम् पर्वदेशश्रियाणम् ष्टास्मेवत्यर्गस्वर्यन्ददक्ष आश्रायो देनवस्यन्दमानाः अञ्जस्तमुद्रमवधि पुरापः श्रायमानोर्णीतसोमम् त्रिगदृगेष्वभिवत्सुतस्य आसायकम् मखवा दत्तवज्रम् अहन्नेनम् प्रथमजामहीनाम् रिन्द्रायम् प्रथमजामहीनाम् आन्मायि नामविनाप्लोतमायाः आत्सूर्येन्द्रनेन्द्यामुशासम् आदीग्नाशत्रोऽन्न किला विवित्से अहम् वृत्रम् वृत्ततरम् व्यगुंसम् इन्द्रोपद्रेण महतावधेन स्कन्धागुंसी वकुंसेनाभिवृग्ना अहिष्यत उपपृथिव्याम् अयोध्येव दुर्मदाहि जुह्वे महावीरन्द्रविवाधमृजीषम् नादारेरस्य समृतम् वधानाम् सगुरुजानाप्यभिषन्द्रशत्रुः विश्वो विहायारति वसद्दधेहस्ते दक्षिणे श्रवस्य यानसि स्रदद विश्वस्मायि शुध्यसे देवत्राव्यमोहिषे विश्वस्मायित् सुकृदेवारमुन्वति अग्निर्द्वाराव्युन्वति उदुज्जिहानो अभिकामवीरयन्न भुजविश्वाभुवनानि पूर्वथाः आगेतुनादुषमध्वो यजिष्ठः कामन्नाग्ने अभिहर्यदिग्भ्यः श्राणोऽभ्यमूर्तिरचूढ्यः आनोरियम्बहुदाङ्गोमदीविषम् यथे हीक्षतमुदेशु भूषन् अश्विना यज्ञमागतम् दाशुषप्रुदगुंससा भूषारक्षतनोरियम् हिमञ्जज्ञमश्विनार्थयन्ता हिमोरयिञ्जमानाय दत्तम् हिमो पशोन्रक्षताम् विश्वतो नः पूषानः पादसदमप्रयच्छन् हृदे महे सरस्वति सुभगेवाजिनीवति सत्यवाचे भरे मतिम् इदन्ते हव्यम् कृतवत् सरस्वति सत्यवाचे प्रभरे माहवीगुंषि हिमादिचेतुरिता सौभगानि तेभिर्वयगो सुभगासस्याम यज्ञो राजो यज्ञैषेवसूनाम् यज्ञस्य स्यानामृतसुक्षुदीनाम् यज्ञ इष्टपूर्वजिन्दधातु यज्ञो ब्रह्मण्वाग्नमर्प्येतदेवान् अयम् यज्ञवर्धदाङ्गोभिरश्वैः इयम् वेदिस्वत्यासुवीराः इदम् बर्हिरधिबर्हीकुष्यन्या इमम् यज्ञम् विश्वेन वन्तु देवाः भग एव भगवागुम्मस्तु देवाः येन वयम् भगवन्तः स्याम तन्त्वा भगसर्वैद्यो हवीमि समो भगपर एता भवेह भगप्रणेदर्भगसत्यराधः भगेमान्धियमलवदनः भगप्रणोजनयोगोभिरश्वैः भगप्रणुभरिन्वन्तः स्याम शश्वदेस्तमापयन्ति लोकाः शश्वदेस्तमापयन्त्यापः इष्टम् भोक्तगुं शश्वती नागुं समानागुंशाश्वतेन अभिषेष्टानन्तम् लोकम् परमारुरोह इयमेव सा या प्रथमा व्योच्छद सा रूपाणि गुरुदे पञ्च देवी द्वे ससालो वेदस्तन्तमेतद स्नागरम् विदतभूषण्मयोखम् पराण्यागुस्तन्तोऽन्क्रतो धत्वा अन्यान् नावभृत्यादे नगमादे अन्तम् आवोयन्तोदवाहासो अद्य वृष्टिन्ये विश्वे मरुतो धनन्ति अयम् यो अग्निर्मरुतः समिद्धः एतञ्जुषद्धङ्गवयो युवानः धाराभरा मरुतो धृष्णोदः मृगान भीमास्तविषेऽपि रूर्मिभिः अग्नयो नशुषु जानारुजीषणः भ्रुमिन्दमन्त उपगावृण्वत यजक्रमे त्रिर्देवः आवेदसन्नीलपृष्ठम् बृहन्तम् बृहस्पतिगुंसदने साधयद्धम् साधत्यो नृन्दमादिदिवागुंसम् हिरण्यवर्णपुरुषगुंसपेम स हि शुचिश्चतपत्रस्य सन्धोः हिरण्यवासीर्षिरस्व वर्षाः बृहस्पतिः सस्वावेशहर्ष्वाः ऊरुसखिभ्य आसुतङ्करिष्ठः भूषग्रस्तवम् हृदे वयम् नरिष्येम कदाचन स्तोतारः स इहस्मसि यास्ते भूषन्नावो अन्तः समुद्रे हिरण्ययैरन्तरिक्षे चरन्ति याभिर्यासि धूर्त्यागुं सूर्यस्य कामेन कृतश्रव इच्छमानः अरण्यान्यरण्यान्यसौ या प्रेव नश्यसि तथा क्रामम् न पृच्छसि हत्वाभिरिव विन्दती सर्वायवदते यदुभावयन्नैवादम् ततो वेश्मेव दृश्यते ततो अरण्यानि सायम् शकटीरिव सत्यति गामङ्गेश आह्वयति गामङ्गेश उपावधीत् पुनरन्यान्यागुंसायम् अकृक्षदिति मन्यते न अरण्यानि रहन्ति अन्यश्चेन्नाभिगच्छति स्वादोः फलस्य जग्ध्वा यत्र कामन्निपद्यते आञ्जनगन्धीगुंसुरभीम् अह्वन्नाम कृषीवलाम् काहम् मृगाणाम् मातरम् अरण्यानीमसिगुंसिषम् आत्महत्या यशवसे
ఉత్తనాసాహ్యాయ చ ఇంద్రత్వావర్తయామసి సుబ్రహ్మాణం వీరవంతం బృహంతం ఉరుంగభీరం వృషబుద్ధమింద్ర సుదర్శముక్రమభిమాదిశాహం అస్మభ్యం చిత్రం వృషణగోరైందాః క్షేత్రియైత్వా నిరుద్యైత్వా ృణశ్చాత్ నాగసంబ్రహ్మణే త్వా కరోమి శివే దేద్యా వా పృథివీ ఉభే ఇమే శందే అగ్నిస్ సహాద్భిరస్తు శందా వా పృథివీ సహోషధీభిరక్షందే జగస్ర ప్రతిశో భవంతు యా దేవీ సురస్ర ప్రతిశః పాదపత్నీరభిజోర్యోమిదిష్టే కాసాన్ వాజిరసాదామి ప్రయక్ష్మయేదు నిర్గంబరాజైః అమోజయక్ష్మాద్దురితాదవర్తి ప్రహ్వాచాన్యదృత్యే చోదమోచి అహావర్తిమవిదశ్వానం అప్యవోద్ధత్రేసు కృతస్య లోకే సూర్యముదంతమసోగ్రాహ్యాయద దేవామున్ధన్నసు జన్వేన సహ ఏలమహమమిక్షేత్రియాద్యామిషుంసాద్ రోముంజామివృణస్య పాశాద్ బృహస్పతే యోమింద్రస్తిరస్వ దివ్యస్యే సాధే ఉపవాచ్యవస్య దత్తగుంరైక్కుస్తు హృదే కీరేజ్ యూయం వాదస్వస్తిభిః సదానః దేవాయిధమింద్రమాజోహువానాః స్వాగృహమీక్షమాణాయన్నమత్సమాయోభోషందోహిసి సగుణశోభమానా కన్యే శుభ్రే తాన్ తాముద్గలా విషావర్ధయంతి సానస్యేమాభాజిహేహ పూర్వం దేవా అపరేణానుపశ్యన్మాన్యవరైః ప్రాణి వేదాని దేవా అయమస్మీతి మాం అహగం హిత్వా శరీరం జరసః పరస్తాద్ ప్రాణాపానో చక్షుశ్రోత్రం కాజం మనసి సంభృతాం హిత్వా శరీరం జరసః పరస్తాద్ ఆభూదిం భూదిం వయమశ్నవామహి ఇమా ఏకతా పృషదోయా ప్రథమా వ్యోచ్ఛన్ తా దేవ్యః పర్వదే పంచ రూపా శశ్వతేర్నావృజ్యంతి నగమంత్యంతం భూనాంతాధీతేన పుత్రాణామూర్మ్యా ఆదిత్యానాం తేజసా విశ్వేషాన్ దేవానాం కృతునా మృతామేమ్నా జుహోమి స్వాహా అభిభూతిరహమాగమం ఇంద్రసఖా స్వాయుధ ఆశ్వాసాసు దుశ్శహః ఇదం వచ్చో అగ్నినా దత్తమాగాద్ యశోభగసహోదోవరం చ దీర్ఘాయిత్వాయ శతసారదాయ ప్రతిగృహ్ణామి మహతే వీర్యాయ ఆయురసి విశ్వాయురసి సర్వాయురసి సర్వమాయురసి సర్వం మహాయుర్భూయాత్ సర్వమాయుర్గేషం అగ్నిర్ధర్మేణాన్నాద మృత్యుర్ధర్మేణాన్నపతి బ్రహ్మక్షత్రగ్రస్వాహాజాపతి ప్రణేత బృహస్పతి ప్రయేత హిమపంథాః చంద్రమాః పునరసు స్వాహా అగ్నిరన్నాదోన్నపతి అన్నాజ్యమస్మిని యజ్ఞేజమానాయ దాదు స్వాహా సోమో రాజారాజపతి ఆజ్యమస్మిని యజ్ఞేజమానాయ దాదు స్వాహా వరుణ సమ్రాట్ సమ్రాట్పతి సామ్రాజ్యమస్మిని యజ్ఞేయజమానాయ దాదు స్వాహా మిత్ర క్షత్రం క్షత్రపతి క్షత్రమస్మిని యజ్ఞేయజమానాయ దాదు స్వాహా ఇంద్రాబలం బలపతి బలమస్మిని యజ్ఞేయజమానాయ దాదు స్వాహా బృహస్పతి బ్రహ్మ బ్రహ్మపతి బ్రహ్మాస్మిని యజ్ఞేయజమానాయ దాదు స్వాహా సవితా రాష్ట్రగం రాష్ట్రపతి రాష్ట్రమస్మిని యజ్ఞేయజమానాయ దాదు స్వాహా భూషా విషాం విట్పతి విషమస్మిని యజ్ఞేయజమానాయ దాదు స్వాహా సరస్వతి పుష్టి పుష్టిపత్ని పుష్టిమస్మిని యజ్ఞేయజమానాయ దాదు స్వాహా పుష్టాపశూనాం మిథునానాగం రూపకర్తృపపతి రూపేణాస్మిని యజ్ఞేయజమానాయ పశూన్ దాదు స్వాహా సతీం పాహిర్ ప్రవాన్ వృషభోయోమదీనాం యోగోద్రభిద్ద్రిభ్యోహరిష్ఠా సైంద్రచిత్రాగం అభిద్రం దివాజాన్ ఆదే సుష్మా వృషభయేదు పశ్చాత్ ఉత్తరాదరాగా పురస్కాద్ ఆ విశ్వతో అభిసమే తర్వాన్ ఇంద్రద్యుమ్నగుణసువర్వధ్యే హ్యస్మే ప్రోశ్వస్మై పురోరథం ఇంద్రాయ సూషమర్చద అవీకేచిత్ లోకృద్ సంగే సమత్సువృత్ర అస్మాకం బోధిచోదిత అభందామం నికేషాం జ్యాకాజిజన్మసు ఇంద్రం వయగుంసు నాసీరం అస్మిన్ యజ్ఞే హవామహే ఆవాజీరుపునాగమద్ ఇంద్రాయ సునాసీరాయ సృజాజ్యోతున హరిః విశదాం ప్రతిమేధిర ప్రహర్యాని కృతమంజస్మై హర్యశ్వాయ భరతా సుజోషాః ఇంద్రత్వవిద్బ్రహ్మణా వావృధానః సునాసీరే హవిరదింద్రస్వ వయస్సు వర్ణాపురేదింద్రం ప్రేమేధాశ్రయోనాథమానాః అవర్థాంతమోర్నుహి బూర్ధుయక్షుః మధ్యస్థాన్యదేవ వృత్తాన్ మహదింద్రాయ గాయత మరుదావృత్రహంతమం ఏ నత్యోగ్రదేందృతావృధ దేవం దేవాయ జాగృవి
कामेकाः नान्थालाकुलिपरिमापतन्ति अनावृतेनान्प्रथमन्त्रदेवाः सोपर्णञ्जक्षस्तनुवा विधेय एवावन्दस्वर्णम् बृहन्तम् ्रवीद्विश्वाभिभेषिनाश्वशम्भुवम् आपश्च विश्वभेषजीः तदप्सुरे सरस्वती गोश्वश्वेषयन्मधो तेन मे वाजिनीवति मुखमन्धि सरस्वती या सरस्वती वैशम्भर्या तस्यास्व तस्यास्ते भक्षीया तस्यास्ते भूयिष्ठवाजो भूयास्म अहं वदस्मि वदसि त्वमेतद् ममासि योनिस्तव योनिरस्मि ममैव सनुवः हव्यान्यज्ञे पुत्रः पित्रे लोककृत्यादवेदः यैव सन्धत्र सन्दन्ताज्ञे प्राणेन वाचामसाभिर्मि श्रोमासन्दमायुर्मा प्रहासीत् ज्योतिषात्मा वैश्वानरेणोपतिष्ठे अयम् जयो निरृत्वयः यतो जातो अरोजथाः कन्ध्यानन्न आरोह तथा नोवर्तयारयम् जाते अग्ने यज्ञयातमस्ते यारोहात्मात्मानम् अच्छावसौणि कृण्वन्नक्मेणर्या पुरूणि यज्ञो भूत्वा यज्ञमासीदस्वाञ्जोनिम् जातवेदो भुवाजायमानस्रक्षयेः उपावरोह जातवेदः पुनस्त्वम् देवेभ्यो हव्यम् वहनः प्रजानन् आयि पुजागुरेमस्मादिधेः अजस्वादीधिरोद्रोणे तमिन्द्रञ्जो हवीमिमकवानमुग्रम् छत्रादधानमप्रतिष्कृतगुंशभागुंसि अगुंहिष्ठो गीर्भिराधिज्ञो ववर्तत रायेनो विश्वासुपथाकृणोद वज्री त्रिगद्रुगेषु महिषो यवाशिरन्द विसुष्मस्तुपद सोममपि वत्सुष्ठुनासुतयथावसद श्रीं ममाधमहि कर्म कर्तवे महामुरुम् सैनगुंसश्च देवम् देवः सत्यम् जगुं सत्येन्द्रः ृत्वाय गातुम् नृगन्द्रपदे देवहूतोस्वापयोदभीतये सुहन्तु एवापाहि प्रत्नथामुन्दत्वा श्रुतिब्रह्मवावृधस्वादगेभिः आविस्वर्यम् कृणुहिभिगायन्द्रतन्धि अग्ने बाधस्वविधो मृधस्व अपामी वाहपरक्षागुंसिषेध तस्मात् समुद्रात् बृहतो दिवो नः अपाम् भूमानमुपनस्तृजेह यज्ञप्रतिष्ठतु मधौ सिषेवाहात्वासन्तु दीर्घमाय विजमानाय कृण्वन् अथामृतेन चरितारमन्धि इन्द्रश्चुनावद्वितनोदिशीरम् संवत्सरस्य प्रतिमानमेतद् अर्घस्य ज्योतिश्चिताज्येष्ठम् संवत्सरगोसुनवत्सीरमेतद् इन्द्रस्य राधप्रगितम् पुरुत्मना अधर्करूपम् विमानमेति द्वादशारे प्रतिरक्षते पुरुषाः अश्वायन्तो गभ्यन्तो वाजयन्तः हवामहे त्वोपगन्तवाहु आभूषन्तस्त्वासुमतोऽनुवायाम् अयमिन्द्रत्वासुनगुहुवेम इति द्वितीयाष्टके पञ्चमः प्रश्नः समाप्तः।